गुड मॉर्निंग चिल्ड्रन, हाउ आर यू ऑल? आई होप यू ऑल आर फाइन एट योर होम। टुडे वी आर गोइंग टू रिसाइट सम श्लोकाज फ्रॉम स्तोत्र सुधा। प्लीज ओपन पेज नंबर 15। रिपीट आफ्टर मी। फर्स्ट लिसन केयरफुली, देन रिपीट आफ्टर मी। प्रणम्य शिरसा देवम्, प्रणम्य शिरसा देवम्, प्लीज रिपीट। गौरीपुत्रं विनायकम्, गौरीपुत्रं विनायकम्, गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यम्, भक्तावासं स्मरे नित्यम्, आयुः कामार्थसिद्धये, आयु कामार्थ सिद्धये, प्लीज रिपीट आफ्टर मी। प्रणम्य शिरसा देवम्, प्रणम्य शिरसा देवम्, गौरीपुत्रं विनायकम्, गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यम्, भक्तावासं स्मरे नित्यम्, भक्तावासं स्मरे नित्यम्, आयुः कामार्थसिद्धये, आयुः कामार्थसिद्धये, प्रथमं वक्रतुण्डं च, प्रथमं वक्रतुण्डं च, प्लीज रिपीट आफ्टर मी। प्रथमं वक्रतुण्डं च, एकदन्तं द्वितीयकम्, एकदन्तं द्वितीयकम्, तृतीयं कृष्णपिङ्गाक्षम्, तृतीयं कृष्णपिङ्गाक्षम्, गजवक्त्रं चतुर्थकम्, गजवक्त्रं चतुर्थकम्, प्रथमं वक्रतुण्डं च, प्रथमं वक्रतुण्डं च, एकदन्तं द्वितीयकम्, एकदन्तं द्वितीयकम्, तृतीयं कृष्णपिङ्गाक्षम्,
तृतीयं कृष्ण पिंगाक्षं गजवक्त्रं चतुर्थकं गजवक्त्रं चतुर्थकं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च लंबोदरं पंचमं च लंबोदरं पंचमं च षष्ठं विकटमेव च षष्ठं विकटमेव च लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च सप्तमं विघ्नराजं च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं धूम्रवर्णं तथाष्टमं धूम्रवर्णं तथाष्टमं लंबोदरं पंचमं च लंबोदरं पंचमं च षष्ठं विकटमेव च षष्ठं विकटमेव च सप्तमं विघ्नराजं च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकम् धूम्रवर्णं तथाष्टमं नवमं भालचंद्रं च नवमं भालचंद्रं च नवमं भालचंद्रं च दशमं तु विनायकं दशमं तु विनायकं दशमं तु विनायकं एकादशं गणपतिं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशं तु गजाननं द्वादशं तु गजाननं Children, repeat after me. प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं
भक्तावासं स्मरे नित्यम् आयुः कामार्थ सिद्धये प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुः कामार्थ सिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षम् गजवक्त्रं चतुर्थकम् लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं स धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुः कामार्थ सिद्धये चिल्ड्रन प्लीज रिपीट प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं
गजवक्त्रं चतुर्थकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। लंबोदरं पञ्चमं च षष्ठं विकटमेव च लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमम्। नवमं भालचन्द्रं च दशमं तु विनायकम् नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् एकादशं गणपतिं द्वादशं तु गजाननः। Thank you, children. Please learn it.